नमस्ते प्रिय प्रेक्षकाः। अत्र श्रीमदा कल्याणवर्मणा रचितात् सारावली नामकात् ज्योतिषग्रन्थात् 19विंशतितम अध्यायात् समुद्धृतः तृतीयः श्लोकः अहमत्र पठामि। अध्यायेऽस्मिन् षड्ग्रहयोगानां निरूपणमेव सारावलीकारेण कृतमस्ति। अत्र षड्ग्रहाणां योगे जातः नरः कीदृशः भवति इति आचार्यः सविशदं विशदीकरोति। अत्र 19विंशतितम अध्यायात् तृतीयः श्लोकः अहमत्र पठामि। भवन्तः श्लोकमिमं पठन्तु। चोरः परदाररथ कुष्ठी स्वजनेर्निराकृतो मूर्खः स्थानभ्रष्टो विसुदो बुधेन्दु रव्यारशनि शुक्रैः। अत्र योगेऽस्मिन् जातः जनः नरः कीदृशः भवति इति कल्याणवर्मा विशदीकरोति। योगेऽस्मिन् जातः नरः चोरः भवति। चोरयति इति चोरः, सः चौर्यशीलयुक्तः भवति, सः स्तेनः भवति इत्यर्थः। पुनः सः परदाररथः भवति। परस्य दारायां रथः परदाररथः। अन्येषां स्त्रीषु अस्य आसक्तिः विद्यते इत्यर्थः। पुनः सः कुष्ठी भवति। कुष्ठरोगमस्य अस्ति इति कुष्ठी, सः कुष्ठरोगयुक्तः भवति। पुनः सः स्वजनेर्निराकृतः भवति। स्वजनैः स्वबन्धुभिश्च परित्यक्तः भवति इत्यर्थः। पुनः सः मूर्खः भवति, सः मूर्खस्वभावयुक्तः भवति इत्यर्थः। पुनः सः स्थानभ्रष्टः भवति, सः स्थानात् भ्रष्टः भवति। पुनः सः विसुदः भवति। विगतः सुधः इस्य सः विसुदः, सः सुदेः हीनः भवति इत्यर्थः। अत्र योगः अयं समीचीनयोगः न भवति। योगेऽस्मिन् समीचीनत्वं न दृश्यते। धन्यवादः।